वायो वा पामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति वै आयतनवान् भवति वेद यो वेद आयतनवान् भवति यो मुष्यतपद आयतनम् वेद आयतनवान् भवति आहो वा अमुष्यतपद आयतनम् आयतनवान् भवति य एवम् वेद यो वामायतनम् वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनम् ै चन्द्रमस आयतनम् आयतनवान् भवति य एवम् वेद यो वेदा वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयत वेद यो पामायतनम् वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पचन्यस्यायतनम् वेद आयतनवान् भवति आहो वै पश्चन्यस्यायतनम् आयतनवान् भवति य एवम् वेद यो आयतनवान् भवति संवत्सरो अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् वेद आयतनवान् भवति रापो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवम् वेद यो नाम प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति राजा विराजा यम साहिने नमो भयं भई इश्वरनायको महें समय कामन काम कामय यमित्यम कामेश्वरो भई इश्वरनोदातो कुबेरायो भई इश्वरनायम महा अनन्तरायाय सर्वो मोति यात्र उत्तम सर्वसरीत्यै सर्वमेव तेनाप्नोति सर्वम् चेति यो एतादौ सर्वप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरे नरस्त महेश्वरः कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो रुद्र प्रजोदयाते आथे ततपुरषाय वित्महे महादेवाय दीमहे तन्नो रुद्र प्रयোদया आथे आदित्याय तन्नो रुद्र प्रयোদया